नमो भगवते वासुदेवाय। अथ 850तमोऽध्यायः। श्रीशुक उवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः। दृष्ट्वा तमागतं पार्था मुकुन्दमखिलेश्वरम् उत्तस्थुर्युगपदवीराः प्राणामुख्यमिवागतं। परिष्वज्याच्युतं वीरा अङ्गसङ्गहतैनसः। सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः। युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं। फाल्गुनं परिरभ्याथ यमाभ्यां चाभिवन्दितः। परमासन आसीनं कृष्णमनिन्दिता। नवोढाव्रीडिता किञ्चित् क्षणैरेत्याभ्यवन्दत। तथैव सात्यकिः पार्थैः पूजितश्चाभिवन्दितः। निशसादासनेऽन्ये च पूजिताः पर्युपासत। पृथां समागत्य कृताभिवादनस्तयातिहार्दार्द्रदृशाभिरम्भितः। आपृष्टवान्स्तां कुशलं सहस्नुषां। पितृष्वसारं परिपृष्टबान्धवः। तमाह प्रेमवैक्लव्य रुद्धकण्ठाश्रुलोचना। स्मरन्ती तान् बहून् क्लेशान् क्लेशापायात्मदर्शनं। तदैव कुशलं नोऽभूत् सनाथास्ते कृता वयं। ज्ञातीन्नः स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया। न तेऽस्ति स्वपरभ्रान्तिर्विश्वस्य सुहृदात्मनः। तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः। युधिष्ठिर उवाच किं न आचरितं श्रेयो न वेदाहमधीश्वर। योगेश्वराणां दुर्दर्शो यन्नो दृष्टः कुमेधसाम्। इति वै वार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं। जनयन्नयनानन्दमिन्द्रप्रस्थौकसां विभुः। एकदा रथमारुह्य विजयो वानरध्वजं। गाण्डीवं धनुरादाय तूणौ चाक्षयसायकौ। साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं वनं। बहुव्यालमृगाकीर्णं प्राविशत् परवीरः। तत्राविध्यच्छरैर्व्याघ्रान् सूकरान् महिषान् रुरून्। शरभान् गवयान् खड्गान् हरिणान् छससल्लकान्। तान् निन्युः किङ्कराराज्ञे मेध्यान् पर्वण्युपागते। त्रिट्परीतः परिश्रान्तो बिभत्सुर्यमुनामगात्। तत्रोपस्पृश्य विशदं पीत्वा वारिमहारथौ। कृष्णौ ददृशतुः कन्यां चरन्तीं चारुदर्शनां। तामासाद्य वरारोहां सुद्विजां रुचिराननां। पप्रच्छ प्रेषितः सख्या फाल्गुनः प्रमदोत्तमां। का त्वं कस्यासि शुश्रोणि कुतोऽसि किं चिकीर्षसि। मन्ये त्वां पतिमिच्छन्तीं सर्वं कथय शोभने। कालिन्द्युवाच
अहं देवस्य सवितुर्दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममास्थिता नान्यं पतिं वृणे वीर तमृते श्रीनिकेतनं तुष्यतां मे स भगवान् मुकुन्दो नाथ संश्रयः कालिन्दीति समाख्याता वसामि यमुना जले निर्मिते भवने पित्रा यावदच्युतदर्शनं तथा वदद गुडाकेशो वासुदेवाय सोपितां रथमारोप्य तद्विद्वान् धर्मराजमुपागमत् यदैव कृष्णः सन्दिष्टः पार्थानां परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवांस्तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये खाण्डवं दातु मर्जुनस्याससारथिः सोऽग्निस्तुष्टो धनुरदाद् धयाञ्छ्वेतान् रथं नृप अर्जुनायाक्षयौ तूणौ वर्म चाभेद्यमस्त्रिभिः मयश्च मोचितो वह्नेः सभां सख्य उपाहरत् यस्मिन् दुर्योधनस्यासीज जलस्थलदृशिभ्रमः सतेन समनुज्ञातः सुहृद्भिश्चानुमोदितः आययौ द्वारकां भूयः सात्यकिप्रमुखैर्वृतः अथोपयेमे कालिन्दीं सुपुण्यर्तवृक्षऊर्जिते वितन्वन् परमानन्दं स्वानां परममङ्गलं विन्दानुविन्दावावन्त्यौ दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां न्यषेधतां राजाधिदेव्यास्तनयां मित्रविन्दां पितृश्वसुः प्रसह्य हृतवान् कृष्णो राजन् राज्ञां प्रपश्यतां नग्नजिन्नाम कौसल्य आसीद् राजातिधार्मिकः तस्य सत्याभवत्कन्या देवी नाग्नजिती नृप न तां सेकुरु नृपावोढुमजित्वा सप्तगोवृषान् तीक्ष्णशृङ्गान् सुदुर्धर्षान् वीरगन्धासहान् खलान् तां श्रुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पतिः जगाम कौसल्यपुरं सैन्येन महतावृतः स कोसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हणेनापि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिषो मलाः करोतु सत्या यदि मे धृतो व्रतैः यत्पादपङ्कजरजः शिरसा बिभर्ति श्रीरब्जजः स गिरिशः सह लोकपालैः लीलातनूः स्वकृतसेतुपरीप्सयेषः काले दधत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः श्रीशुक उवाच तमाह भगवान् हृष्टः कृतासनपरिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन श्रीभगवानुवाच नरेन्द्रयाच्या कविभिर्विगर्हिता
राजन्यबन्धोर्निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदा वयं। राजोवाच कोऽन्यस्तेभ्यधिको नाथ कन्यावर इहेप्सितः गुणैकधाम्नो यस्याङ्गे श्रीर्वसत्यनपायिनी। किं त्वस्माभिः कृतः पूर्वं समयः सात्वतर्षभ पुंसां वीर्यपरीक्षार्थं कन्यावरपरीप्सया। सप्तैते गोवृषावीर दुर्दान्ता दुरवग्रहाः एतैर्भग्नाः सुबहवो भिन्नगात्रा नृपात्मजाः। यदि मे निगृहीताः स्युस्त्वयैव यदुनन्दन वरो भवानभिमतो दुहितुर्मे श्रियः पते। एवं समयमाकर्ण्य बद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यगृह्णाल्लीलयैव तान्। बद्ध्वा तान् दामभिः सौरिर्भग्नदर्पान् हतौजसः व्यकर्षल्लीलया बद्धान् बालो दारुमयान् यथा। ततः प्रीतः सुतां राजा ददौ कृष्णाय विस्मितः तां प्रत्यगृह्णाद् भगवान् विधिवत् सदृशीं प्रभुः। राजपत्न्यश्च दुहितुः कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातश्च परमोत्सवः। शङ्खभैर्यानकानेदुर्गीतवाद्यद्विजाशिषः नरा नार्यः प्रमुदिताः सुवासहस्रगलङ्कृताः। दशधेनुसहस्राणि पारिबर्हमदाद्विभुः युवतीनां 3,000 निष्कग्रीवसुवाससां। नवनागसहस्राणि नागाच्छतगुणान् रथान् रथाच्छतगुणानश्वा नश्वाच्छतगुणान् नरान्। दम्पतीरथमारोप्य महत्या सेनयावृतौ स्नेहप्रक्लिन्नहृदयो यापयामास कोसलः। श्रुत्वैतदरुरुधुर्भूपा नयन्तं पथि कन्यकां भग्नवीर्याः सुदुर्मर्षा यदुभिर्गोवृषैः पुरा। तानस्यतः सरव्रातान् बन्धुप्रियकृदर्जुनः गाण्डीवीकालयामास सिंहः क्षुद्रमृगानिव। पारिबर्हमुपागृह्य द्वारकामेत्य सत्यया रेमे यदूनामृषभो भगवान् देवकीसुतः। श्रुतकीर्तेः सुतां भद्रामुपयेमे पितृष्वसुः कैकेयीं भ्रातृभिर्दत्तां कृष्णः सन्तर्दनादिभिः। सुतां च मद्राधिपतेर्लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः ससुपर्णः सुधामिव। अन्याश्चैवं विधा भार्याः कृष्णस्यासन् सहस्रशः भौमं हत्वा तन्निरोधा दाहृताश्चारुदर्शनाः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिष्युद्वाहो नामाष्टपञ्चाशत्तमोऽध्यायः।